नमस्ते, मम नाम वन्दना शा। इदानीम् अहम् एक लघुकथां कथयामि। अ, अ, पक्षिणां चतुरः काकः इति मन्यते। अस्य चतुर्काकस्य कथाम् अहं वदामि। एकदा एक काकः बहु दीर्घसमयपर्यन्तम् उड्डयनं कृत्वा किञ्चित् श्रान्तः अनुभवत्। श्रमेण सह पिपासितः भवति। सः जलस्य अन्वेषणं कर्तुं सः अत्र तत्र पश्यति, कुत्रापि जलं न दृश्यते। सः किञ्चित् निराशाम् अनुभवति, चिन्तयति, अहं बहु पिपासितः, जलं न दृश्यते, कुत्रापि जलं न दृश्यते, किं करोमि? तत्समये एव सः वृक्षस्य अधः एकं जलपात्रं पश्यति। हर्षेण झटिति सः तत्र गच्छति। तत्र पात्रे जलम् अस्ति, परन्तु जलं पूर्णं नास्ति। जलम् अधः पूरितम् एव अस्ति। सः एक उपायं करोति। तत्र स्थितः लघुपाषाणखण्डः स्वीकृत्य जलपात्रे क्षिपति। जलम् उपरि आगच्छति। सः जलं पीत्वा तृप्तिम् अनुभवति। सः जलं पिबति, तृप्तिम् अनुभवति। सन्तोषेण ततः अग्रे गच्छति। तर्हि कथा सूचयति, एषा कथा सूचयति, यदि वयं धैर्येण स्वस्य बुद्धेः उपयोगं कुर्मः, यदि वयं स्वस्य धैर्येण यदि सङ्कटसमये वयं धैर्येण स्वस्य बुद्धेः उपयोगं कुर्मः, तर्हि समस्यायाः निवारणं कर्तुं शक्नुमः। धन्यवादः।